लिनक्स प्रोसेसेस् इत्येभिः सह कार्यम् इत्यस्मिन् स्पोकेन ट्यूटोरियल् मध्ये स्वागतम्। अहं लिनक्स प्रयुञ्जे। वयं चिन्तयामः यत् लिनक्स प्रणाल्याः आरम्भम् आदेशानां प्राथमिकसंकल्पनां च भवान् जानाति। यदि इच्छति तर्हि तत् ज्ञानम् अस्मिन् जालपुटे अन्यस्मिन् स्पोकेन ट्यूटोरियल् मध्ये उपलभ्यमस्ति। अपि च जानातु यत् लिनक्स अक्षरसंवेद्यम् अस्ति इति। अस्मिन् ट्यूटोरियल् मध्ये विशेषत्वेन अनुक्ताः सर्वे आदेशाः लघु अक्षरैः टङ्किताः सन्ति। आदौ प्रक्रिया इत्युक्ते किम् इति वदामि। किञ्चन यत् चलत् भवति तन्नाम प्रक्रिया। किञ्चित् शेल सञ्चलति अस्माकम् आदेशान् च स्वीकरोति इति एका प्रक्रिया अस्ति। टर्मिनल उपरि टङ्क्यमानाः आदेशाः सञ्चलन्ति इति एका प्रक्रिया एव। चलच्चित्रे दृश्यमानम् इदं ट्यूटोरियल् इति अपि प्रक्रिया अस्ति। यस्मिन् स्पोकेन ट्यूटोरियल् जालपुटम् उद्घाटितमस्ति सः कार्यान्वितः गवेषकः अपि एका प्रक्रिया अस्ति। शेल स्क्रिप्ट्स् सञ्चलन्ति इत्युक्ते एका प्रक्रिया एव भवति। किञ्चन प्रोग्राम कार्यान्वितं भवति इत्युक्ते प्रक्रिया इति एवं वयं प्रक्रियां व्याख्यातुं शक्नुमः। प्रक्रियाः भृशम् अस्मत् सदृशाः सन्ति। ते जायन्ते म्रियन्ते अपि। तेषां पालकाः बालकाः च भवन्ति। प्रथमं तावत् शेल प्रक्रियायाः विषये पठेम। प्रणाल्यां लॉगिन् कृते सति एव लिनक्स कर्नेल इत्यनेन शेल प्रक्रिया आरभते। अस्मिन् स्तरे एतावत् ज्ञानं पर्याप्तं भवेत् यत् लिनक्स कर्नेल इति लिनक्स प्रणाल्याः सारमस्ति। अस्मिन् अतीव आवश्यकानि अङ्गानि सन्ति यैः लिनक्स सञ्चाल्यते। शेल उपयोक्तृ आदेशानाम् अन्याः सर्वाः प्रक्रियाः निर्माति उत्पादयति वा। अथ टर्मिनल उद्घाटयामः। वयं टर्मिनल इत्यत्र आदेशस्य $चिह्नाकारं संसूचकं द्रष्टुं शक्नुमः। इदं शेल प्रक्रियायाः कार्यम्। अधुना कञ्चित् आदेशं टङ्कयामः। चिन्तयतु दते एंटर च नुदतु। अस्मिन् कृते सति एव शेल प्रक्रिया दते नाम्नः प्रक्रियाम् आरभेत। अधुना शेल प्रक्रिया दते प्रक्रियाम् उदपादयत्। नाम वयं वक्तुं शक्नुमः यत् शेल प्रक्रिया दते प्रक्रियायाः पिता अस्ति, अपि च दते प्रक्रिया शेल प्रक्रियायाः बालिका अस्ति। एकवारं दते प्रक्रियया प्रणाल्याः दिनाङ्कः समयः च दर्शितः चेत् तदनु सा म्रियेत। किञ्चन शेल अन्यां शेल प्रक्रियाम् अपि जनयितुं शक्नोति। अन्य प्रक्रियायाः जननं प्रक्रियायाः निर्माणं वा इत्येषा प्रक्रिया स्पॉनिंग इति उच्यते। अन्यां शेल प्रक्रियां जनयितुं केवलं टर्मिनल इत्यत्र गच्छतु, टङ्कयतु च sh एंटर नुदतु। वयं टर्मिनल इत्यत्र आविर्भवत् नूतनं संसूचकं पश्याम। अधुना अस्माकं मूलं शेल यस्य नाम शेल1 इति भवतु, येन शेल इत्यस्य इतोपि एकः बालकः जनितः, तं वयं शेल2 इति वदामः। अधुना भवान् आदेशस्य नूतन संसूचके आदेशं सञ्चालयितुं शक्नोति। अथ ls आदेशं सञ्चालयामः। अधुना संसूचके टङ्कयतु ls एंटर नुदतु च। वयं सञ्चिकानां सन्धारिकाणां च आवलिं द्रष्टुं शक्नुमः। अधुना ls नाम्ना नूतना प्रक्रिया निर्मिता। अत्र ls इत्यस्य पिता शेल2 इति अस्ति, अपि च शेल1 इति ls इत्यस्य पितामहः अस्ति। शेल2 इत्यस्य ls इति बालकः अस्ति। शेल1 इत्यस्य बालकः शेल2 इति अस्ति। शेल2 मारयितुं नूतन संसूचके टङ्कयतु exit एंटर नुदतु। अनेन शेल2 हतं भवेत्। अपि च वयम् आदेशस्य मूल संसूचके पुनः भविष्यामः। प्रक्रिया वयं च इति अनयोः सादृश्यं मनसि धृत्वा एव वयं ज्ञातुं शक्नुमः यत् अस्मासु प्रत्येकस्य केचन धर्माः भवन्ति ये अस्मान् अभिज्ञापयन्ति। ते विशेषाः अस्माकं नाम, पितृनाम, जन्मदिनाङ्कः, पान् कार्ड क्रमाङ्कः इति एते भवितुम् अर्हन्ति। तथैव प्रक्रियाणाम् अपि विशेषाः भवन्ति, यथा PID प्रोसेस ID, PPID पेरेंट प्रोसेस ID, स्टार्ट टाइम इत्यादयः। एषु बहवः धर्माः कर्नेल इत्यनेन प्रोसेस सारण्याम् अनुरक्षिताः भवन्ति। एकमात्रं पूर्णाङ्कमूल्यं PID इति उच्यते, येन प्रत्येकं प्रक्रिया स्पष्टा भवति। प्रक्रियाजननसमये एव कर्नेल इत्यनेन PID विधीयते। पितृप्रक्रियायाः PID नूतनप्रक्रियां जनयति। चिन्तयतु P1 इति P1 प्रक्रियायाः PPID इति उच्यते।
विद्यमानस्य शेल इत्यस्य पिद् द्रष्टुं संसूचके टङ्कयतु एचो स्पेस $, एंटर नुदतु। एकः क्रमाङ्कः दृश्येत, स एव विद्यमानस्य शेल इत्यस्य पिद् स्यात्। प्रक्रियाणां विषये चर्चासमये वयं बहुवारं पीएस इति एकम् आदेशं प्रयुञ्ज्महे। पीएस इत्युक्ते प्रोसेस्ड टेस्ट इति आदेशः प्रणाल्यां सञ्चाल्यमानाः प्रक्रियाः दर्शयति। यदि वयं एनम् आदेशं कमपि पर्यायं विना सञ्चालयामः तर्हि किं भवति इति पश्यामः। टङ्कयतु पीएस एंटर नुदतु। इत्थम् उपयोक्तुः स्वामित्वे विद्यमानानां सर्वासां प्रक्रियाणाम् आवलिं पश्येम। सीएमडी इति शीर्षकस्य अधः भवान् प्रक्रियायाः नाम द्रष्टुं शक्नोति। एतत् विहाय भवान् द्रष्टुं शक्नोति पिद्, टीटीवाई अथवा कंसोल यत्र प्रक्रिया सञ्चलन्ती अस्ति। यदा प्रक्रिया आरब्धा तदा आरभ्य एतत् टाइम इत्युक्ते टोटल प्रोसेसर टाइम उपयुज्यमानमस्ति। मम यन्त्रे इदं प्रक्रियाद्वयं दर्शयति। एका अस्ति बैश नाम शेल प्रक्रिया यां वयम् उपयुञ्जानाः स्मः। अन्या अस्ति सैव पीएस प्रक्रिया। अन्यत् एकम् अत्र ध्यातव्यं यत् शेल प्रक्रियायाः पिद् एचो स्पेस $, इत्यनेन आदेशात् दर्शितेन पिद् इत्यनेन समानं भवति। यदि वयं सबशेल जनयामः तर्हि पश्यामः किं भवति इति। टर्मिनल इत्यत्र टङ्कयतु sh एंटर नुदतु। अधुना नूतनपङ्क्तौ आविर्भवति नूतने संसूचके टङ्कयतु ps एंटर नुदतु। अधुना अस्याम् आवल्यां प्रक्रियात्रयं पश्यामः। तत्र sh इति इतोऽपि एका प्रक्रिया संयोजिता। अत्र पुनः जानातु यत् बैश प्रक्रियायाः पिद् समानमेव भवति यथा पूर्वं दृष्टम्। ps इत्यस्य बहवः पर्यायाः सन्ति। वयं प्रथमं पर्यायं पश्यामः। सः आवलिबद्ध प्रक्रियाणां कृते बहून् धर्मान् दर्शयति। अधुना संसूचके टङ्कयतु ps स्पेस -f एंटर नुदतु। अनेन पुनः प्रक्रियात्रयं दृश्येत यथा पूर्वम्। बैश sh ps -f च। अत्र भेदः नाम इदानीं केवलम् अधिकाः धर्माः सूचिबद्धाः। uid यूजरनेम ददाति यः प्रक्रियाम् आरभत। तथैव इदं ppid अपि दर्शयति यत् पितृप्रक्रियायाः पिद् अस्ति येन च प्रक्रिया निर्मिता अस्ति। यथा पश्यतु बैश प्रक्रिया sh प्रक्रियायाः पिता अस्ति। अतः बैश इत्यस्य पिद् sh प्रक्रियायाः ppid इत्यनेन समानं भवति। तथैव sh प्रक्रिया ps प्रक्रियायाः पिता अस्ति। अतः sh प्रक्रियायाः पिद् ps -f प्रक्रियायाः ppid इत्यनेन समानं भवति। C इति अक्षरं प्रोसेसर यूटिलाइजेशन द्योतयति। साम्प्रतम् इदं प्रक्रियायाः कालावधौ उपयुज्यमानस्य प्रोसेसर इत्यस्य प्रतिशतं प्रयोगस्य पूर्णाङ्कमूल्यमस्ति। अस्मिन् सन्दर्भे इदं शून्यत्वेन दर्शितं भवेत् यतो हि अत्र प्रयोगः न्यूनः अस्ति। stime क्षेत्रं प्रक्रियायाः आरम्भसमयं वदति। अवशिष्टम् अस्माभिः ps इत्यस्य सञ्चालनसमये आदावेव दृष्टमस्ति। प्रक्रियायाः प्रकारद्वयं भवति। प्रथमा उपयोक्तृ प्रक्रिया सा उपयोक्तृभिः आरभ्यते यथा ps अथवा तन्निमित्तं सञ्चाल्यमानाः बहवः आदेशाः। अन्या अस्ति प्रणाली प्रक्रिया। इमाः प्रक्रियाः प्रायः प्रणाली आरम्भसमये अथवा यूजर लॉगिन समये प्रणाल्या आरभ्यन्ते। प्रणाली प्रक्रियायाः उदाहरणं बैश इति भवितुम् अर्हति। कदाचित् अस्माभिः सर्वाः प्रक्रियाः द्रष्टव्याः भवन्ति यथा प्रणाली प्रक्रिया उपयोक्तृ प्रक्रिया च। ततः वयं -e A च इति पर्यायौ प्रयुञ्ज्महे। टर्मिनल इत्यत्र गच्छतु। संसूचके टङ्कयतु ps स्पेस -e एंटर नुदतु। वयं प्रक्रियाणां दीर्घाम् आवलिं द्रष्टुं शक्नुमः। अनेकानि पर्णानि युगपत् द्रष्टुं संसूचके टङ्कयतु ps स्पेस -e स्पेस वर्टिकल बार स्पेस मोरे एंटर नुदतु। बहूनां प्रक्रियाणाम् आवली एकस्मिन्नेव गवाक्षे मातुं मोरे कारणीभूतं भवति इति वयं जानीमः। यदा एंटर
नुदामः तदा वयं प्रक्रियाणाम् आवलीं द्रष्टुं शक्नुमः। अस्याम् आवल्यां प्रथमा प्रक्रिया आकर्षिका अस्ति। एषा इनिट प्रक्रिया इति उच्यते। अस्याः एव अन्याः प्रक्रियाः उत्पद्यन्ते। अस्याः एकम् इति पिद् भवति। संसूचके पुनः आगन्तुं q नुदतु। इत्थं पाठेऽस्मिन् वयं प्रक्रियां, शेल प्रक्रियां, प्रक्रियायाः निर्मितिं, तत् विशेषान्, तत् प्रकारान् च पठितवन्तः। वयं ps आदेशस्य उपयोगम् अपि पठितवन्तः। अत्र अस्माकं पाठः समाप्यते। स्पोकेन ट्यूटोरियल् इति तल्क् तो a टीचर प्रकल्पभागः। असौ नेशनल मिशन ओन् एजुकेशन थ्रौघ आईसीटी म्हृद् भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken tutorialorg/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठ अनुवादकर्त्री इयं नन्दिनी IIT मुम्बईतः आपृच्छते भवन्तं। संपर्कार्थं धन्यवादाः।